अस्मद्गुरुभ्यो नमः अस्मत्परमगुरुभ्यो नमः अस्मत्सर्वगुरुभ्यो नमः श्रीमते रामानुजाय नमः अस्मद्गुरुपरम्परायै नमो नमः। परं ब्रह्मैवाज्ञं भ्रमपरिगतं संसरति तत्परोपाध्यालीढं विवशमशुभस्यास्पदमिति श्रुतिन्यायापेतं जगति विततं मोहनमिदं तमो येनापास्तं स हि विजयते यामुनमुनिः। अशेषचिदचिद्वस्तुशेषिणे शेषशायिने निर्मलानन्तकल्याण निधये विष्णवे नमः। श्रीमद्वेदार्थसंग्रहे क्रमप्राप्तः चतुस्त्रिंशः वर्गः। तत्र इतरमतेषु वर्णित अभेदश्रुत्यर्थस्य वर्णनं कथमपि न संगच्छते। तत्र अभेदश्रुत्यर्थवर्णनमपि दूषितमेव, दोषदूषितमेव। तत्तु किञ्चिदिव पूर्वमेव भणितमपि अभेदश्रुत्यर्थवर्णनार्थं भागत्यागलक्षणादिकं स्वीक्रियते, यच्च सर्वथा एतत् स्थाने योग्यं नास्ति। तत्र कारणमिदं लक्षणा कदा संभवति? यत्र शक्यार्थः न भवति तत्र लक्षणाकल्पना। शक्त्या एव अर्थ उपवर्णनं भवितुमर्हति चेत् तदानीं लक्षणाकल्पना न योग्या। अन्वय अनुपपत्तिः तात्पर्य अनुपपत्तिर्वा भवति चेत् लक्षणाकल्पना। यथा गंगायां घोषः इत्यत्र गंगा प्रवाहे घोषः आभीरपल्ली ग्रामः न भवितुमर्हति। अन्वयः नोपपद्यते आभीरपल्याः गंगायां प्रवाहरूपे नद्याम्। अतः गंगायाम् इत्यस्य गंगापदस्य गंगातीरम् इत्यर्थः। तदानीं गंगायाम् इति चेत् गंगातीरे इत्यर्थः। अन्वय अनुपपत्तिरस्ति, आभीरपल्याः अन्वयः नोपपद्यते, अतः तत्र लक्षणाकल्पना। अभेदश्रुत्येः अर्थ उपवर्णनार्थं यत्र क्वापि अन्वयः न भवति चेत् तदानीं लक्षणाकल्पना। ततो अन्वय अनुपपत्तिरपि नास्ति, तात्पर्य अनुपपत्तिरपि नास्ति। अभेदः उपपद्यते तच्छब्देन तत् परं ब्रह्म सूक्ष्मचिदचिद्विशिष्टं ब्रह्म। त्वं शब्देन इदं जीवात्मशरीरं स्थूलचिद्विशिष्टं ब्रह्म उच्यते। तत् त्वम् इति तु भवति। इदम् ऐतदात्म्यम् इत्यत्रापि एतच्छब्देन सूक्ष्मचिदचिद्विशिष्टं ब्रह्म कारणं ब्रह्म उच्यते। इदम् इत्यनेन इदमः प्रत्यक्षगतं सम्पूर्णः प्रपञ्चः यः इदानीं परिदृश्यमानः स्थूलरूपेण नाम स्थूलचिदचिद्विशिष्टं ब्रह्म उच्यते। सूक्ष्मचिदचिद्विशिष्टं ब्रह्म कारणं ब्रह्म, स्थूलचिदचिद्विशिष्टं ब्रह्म कार्यं ब्रह्म। तयोः विरोध एव नास्ति। अतः असि इति अभेदः शक्यते, तत्र क्लेशो नास्ति। उभयमपि एकमेव खलु। कारणं ब्रह्म कार्यं ब्रह्म इति।
सूक्ष्मं ब्रह्म स्थूलं ब्रह्म इति। यदि अभेद अर्थ प्रतिपादने विरोधः एव नास्ति, अन्वयः उपपद्यते, तात्पर्येऽपि क्षतिर्नास्ति, तर्हि लक्षणाकल्पना किमर्था? विनैव कारणं लक्षणाकल्पनं क्रियते। कृत्वा तत्रापि एकत्र लक्षणा नास्ति, उभयत्रापि विशेष्यवाचकपदे विशेषणवाचकपदे इति उभयत्रापि लक्षणाकल्पना। यत्र क्वापि लक्षणा विरोधकल्पनं भवति चेत् एकत्र अर्थानुसन्धाने लक्षणाकल्पना क्रियते चेदपि विरोधपरिहारः भवति। यथा गंगायां घोषः इत्यत्र घोषशब्दस्य गंगातीरम् इति लक्षणाकल्पना कृता चेत् आभीरपल्याः अन्वयो भवति इति कृत्वा तत्र विरोधपरिहारः भवति। एवम् उभयत्र लक्षणाकल्पना एव विरुद्धा, उभयत्र लक्षणाकल्पना ततोपि विरुद्धा। अतः भवत्सिद्धान्तदृष्ट्या अभेदपरिकल्पनं कर्तुम्, अभेदश्रुत्यर्थानाम् उपवर्णनं कर्तुं क्रियमाणः यः प्रयासः वर्तते सः सर्वथा शास्त्रसम्मतो नास्ति। अतः अभेदश्रुत्यर्थस्य इतरमते वर्णितायां दुष्टत्वं कीदृशम् इति अत्र प्रदर्श्यते। तदेवोक्तम्, इतरेषु पक्षेषु सामानाधिकरण्य हानिः ब्रह्मणः सदोषता च स्यात्। इतरेषु पक्षेषु सामानाधिकरण्यं तत् त्वम् इत्येवं रूपेण यत् प्रोक्तं तत् सामानाधिकरण्यं हतं भवति, अन्वितं न भवति। यदि अन्वयः कार्यः तर्हि तत् परं ब्रह्म दोषदूषितमित्येव भवति। तद्दोषदूषितत्वपरिहारार्थं भवता मध्ये उपाधिः कल्पनीया, अथवा ब्रह्मैव स्वीयया अज्ञानेन स्वीयया अविद्यया प्रपञ्चरूपेण परिणमते इत्युक्त्वा ब्रह्मणि एव अविद्या अज्ञानम् इति तु अङ्गीकर्तव्यं भवति। अतः सदोषतारूप दुष्टत्वं तत्कथम् इत्येवं रूपेण जिज्ञासायां सत्याम् आचार्याः स्वत एव तत्र तस्य निरूपणं कुर्वन्ति। एतदुक्तं भवति किमिति, ब्रह्मैव एवमवस्थितम् इत्यत्र एवं शब्दार्थभूतप्रकारतया एव विचित्रचेतनाचेतनात्मकप्रपञ्चस्य स्थूलस्य सूक्ष्मस्य च सद्भावः तथा च बहुस्यां प्रजायेया इत्ययमर्थः सम्पन्नो भवति। तस्यैव ईश्वरस्य कार्यतया कारणतया च नानासंस्थानसंस्थितस्य संस्थानतया चिदचिद्वस्तुजातम् अवस्थितम् ब्रह्मैव एव सिद्धान्तदृष्ट्या उपपादयन्ति। प्रथमं ब्रह्मैव एवमवस्थितम्, एवं यत् इदानीं परिदृश्यमानं वर्तते साकाररूपेण प्रपञ्चरूपेण विचित्र स्थिररसरूपेण विद्यमानः यः सूक्ष्मचिदचिद् प्रपञ्चस्य अयं विस्तारः स्थूलचिदचित् प्रपञ्चः तमेव एवमवस्थितम्। तत्र एवम् इत्यस्य शब्दस्य अर्थः अस्माभिः ज्ञेयः।
तदेव एवम् अवस्थितम् एवम् इति चेत् एवं प्रकारेण अवस्थितम् एवं विशेषणरूपेण बहुप्रकारेण वैभवपरिपूर्णरूपेण आसेतु हिमाचलरूपेण नानादेशरूपेण समुद्रपर्वतादिरूपेण तरुगुल्मादिरूपेण विभिन्न अंडरूपेण लोकरूपेण चतुर्दशभुवनरूपेण अंडकोटिब्रह्माण्डरूपेण अवस्थितम् तदेव कारणं ब्रह्म अंडकोटिब्रह्माण्डरूपेण अवस्थितम् अतएव सः परमपुरुषः अंडकोटिब्रह्माण्डनायकः ईश्वरः इति चेत् सः सामान्यः लोकनायकरूपः ईश्वरः चक्रवर्ती सम्राट् रूपः ईश्वरः नास्ति सर्वेषां चक्रवर्ती सम्राट् रूपेण विद्यमानानामपि आहत्य अंडकोटि ब्रह्मांडस्यैव नायकः एव अत्र ईश्वररूपेण अभिहितः तत्तादृशः अयम् इति चेत् तस्य वैभवः अंडकोटि ब्रह्माण्डरूपेण विस्तृतः वैभवः एव क्वालिटीस् विशेषणं प्रकारः एवं प्रकारतया अंडकोटि ब्रह्मांड प्रकारतया सः परमपुरुषः ईश्वरः अभिहितः कीदृशः विचित्र चेतना चेतन प्रपंच रूपेण स्थूल रूपेण स्थूलस्य सूक्ष्मस्य एष एव अंडकोटि ब्रह्मांड रूपेण वर्तते यदा च अस्य प्रपंचस्य लयो भवति तदानीं स एव सूक्ष्मरूपतां भजते कारणरूपतां भजते कारणरूपेणापि तस्य वैभवः एव तादृश विस्तृत प्रपंचरूपेण विद्यमानः सः प्रपंचरूपेण विद्यमानः सः कारणावस्थायाम् अतिसूक्ष्मरूपेण अतिसूक्ष्मम् इति चेत् कियत् सूक्ष्मं तदपि उपवर्णयन्ति नाम रूप विभाग अनर्ह अवस्थारूपेण सूक्ष्मता इदम् इत्थम् एतत् नाम इदम् एतादृशम् एवं रूपम् इत्यपि विभज्य उपपादयितुं न शक्यते तादृशरूपेण एकरूपतां भजते एवं रूपेण सूक्ष्मम् कारणं विहाय ईश्वरं विहाय समस्त चेतनाचेतन प्रपंचस्य नायकरूपेण विद्यमान तम् ईश्वर स्वरूपं विहाय अन्यत् किमपि विभज्य प्रतिपादयितुं न प्रतिपादयितुं किं ज्ञातुमेव न शक्यते अनर्ह अवस्था सा तत्तु एकं तस्य परमपुरुषस्य महद्वैभवम् अघटित घटना सामर्थ्यं तत् तादृशी सूक्ष्मरूपता परमपुरुषस्य अतः आचार्याः भगवद्रामानुजाचार्याः सम्पूर्णं विस्तृतप्रपञ्चं कारणावस्थायां कार्यावस्थायां च विद्यमानं भगवतः वैभवरूपेण आलोकनं कुर्वन्ति यत् शास्त्रेषु तत्तादृशम् आलोकनं वर्तते तत् अस्मत्कृते साक्षात्कारयन्ति निरूप्य प्रतिपाद्य प्रदर्शयन्ति ते अतएव अयं संसारः विभूतिः स च परमपुरुषस्य नित्यविभूतिः विभूतावपि आधिक्यं वैभवं दर्शयन्ति त्रिपाद्विभूतिः सः एषः तु एकपाद्विभूतिविशेषः अत्र अंडकोटिब्रह्माण्डः एव एकपाद्विभूतिः इति चेत्
चतुर्दश भुवन परिमंडित अंडकोटि ब्रह्मांड एकपाद विभूति इति चेत् तर्हि त्रिपाद विभूति एतदपेक्षया त्रिगुण परिमितता तस्य इति चेत् सः लोकः कीदृशः भवेत्, कियान् वैभवशीलः भवेत्। तद् वैभवशीलत्वमपि अस्माभिः किंचिदिव वा मनसा मानसिकरूपेण मनोगोचररूपेण अधिगन्तुं योग्य, यतोहि अधिगमनं तस्य लोकस्य इति चेत् तल्लोकविषयकपरिज्ञानं तु अस्मत्कृते भवेत्, तद् नित्यानुसन्धाने भवेत्। अतः गद्यरूपेण तस्य वैकुण्ठस्य वैभवपरिपूर्तिः भगवत्या महालक्ष्म्या सह संवादं कृत्वा तत्संवादफलरूपेण त्रिपादविभूतेः परिचयं किंचित् अस्मत्कृते अकारयन्, अन्यथा सा विभूतिः किं वर्तते, कियत् स्यात्, कथं स्यात् इत्यपि अस्माभिः चिन्तयितुमपि न शक्येत। यत् चिन्तने भवति तदेव प्राप्तुं शक्यते। अतः वदन्ति खलु लोकेपि सामान्यलोकेपि यद् भवता भाव्यं यद् भवता प्राप्तव्यं तत् प्रथमं भवता मनसा परिकल्पनं करोतु। कृते च परिकल्पने तत् कीदृशमिति अवगन्तुं शक्यते। अनन्तरं प्रयत्नः साध्क्रियते चेत् स च प्रयत्नः सफलप्रयत्नः भवति। अतः तत्तादृशस्य त्रिपाद्विभूतिरूपेण विद्यमानस्य वैकुण्ठस्य परमपुरुषधाम्नः परिचयमपि अकारयन् तेन चतुष्पाद्विभूतिः तस्य वैभवः। अतः एवम् अवस्थितः इति चेत् एवं विस्तृतप्रपञ्चरूपेण त्रिपाद्विभूतिरूपेण एकपाद्विभूतिरूपेण कारणावस्थायां तत्सर्वमपि सूक्ष्मरूपेण तादृशचतुष्पाद्विभूतिः अपि कारणावस्थायां सूक्ष्मरूपेण भवति, तस्मिन्नेव वर्तते। भगवति परमपुरुषे एव वर्तते। तदपि नाम रूप विभाग अनर्घ अवस्था विशेषरूपेण भवति। अतः तत्सर्वमपि तस्य प्रकारः। अतः वदन्ति स्थूलस्य सूक्ष्मस्य च चेतनाचेतनात्मक प्रपञ्चस्य परमपुरुषे प्रकारतया सद्भावः तत्र अन्वयः। एवम् इत्येवं रूपेण यः शब्दः प्रोक्तः तस्य अर्थस्य तादृश प्रपञ्चस्य प्रकारतया अवस्थानम् उपपादयति। तादृश प्रकाररूपेण विद्यमानमेव सः प्रपञ्चरूपेण विस्तारयति इति प्रतिज्ञां करोति। बहुस्यां प्रजायेयेति इत्ययमर्थः तदानीमेव सम्पन्नो भवति। तस्य ईश्वरतया ईश्वरस्य कार्यतया कारणतया च नानासंस्थानसंस्थितस्य ईश्वरः एव परमपुरुषः नानासंस्थानसंस्थितः चेतनाचेतनात्मक नानासंस्थानसंस्थितः। अतः चिदचिद्वस्तु जातमेव संस्थानम्, अन्यत् किमपि नास्ति। चेतनाचेतनमेव संस्थानम्, तस्य ईश्वरस्य संस्थानं, परमपुरुषस्य ईश्वरस्य संस्थानं विशेषणं। नाना संस्थान संस्थितम् इति चेत् नाना प्रकार संस्थितम् इत्यर्थः। अतः चिदचिद्वस्तु जातमेव संस्थानतया अवस्थितम्, प्रकारतया अवस्थितम्। अतः अस्मत् कृते सामानाधिकरण्य श्रुत्यर्थ उपवर्णने अभेद श्रुत्यर्थ उपवर्णने
कोऽपि क्लेशः नास्ति। लक्षणापरिकल्पनस्यापि आवश्यकता नास्ति। विनैव लक्षणापरिकल्पनं शक्त्या एव अर्थबोधः यत्र भवति तत्र लक्षणापरिकल्पनरूप महान् प्रयासः यो वर्तते सोऽपि निष्कारणः। विनैव कारणं लक्षणापरिकल्पनं क्रियते इत्यभिप्रायः। तदग्रे तु पुनः उपपादयिष्यति। तत्र ननु संस्थानरूपेण प्रकारतया एवं शब्दार्थत्वं जातिगुणयोरेव दृष्टं न द्रव्यस्य स्वतन्त्रसिद्धयोग्यस्य पदार्थस्य एवं शब्दार्थतया ईश्वरस्य प्रकारमात्रत्वम् अयुक्तमिति चेत् उच्यते। द्रव्यस्यापि दण्डकुण्डलयादेः द्रव्यान्तरप्रकारत्वं दृष्टमेव। असहजः एकः आक्षेपः। विशेषणतया नाम प्रकारतया अवस्थानं प्रपञ्चस्य इति खलु वदन्ति। प्रकारः नाम विशेषणं, प्रकारत्वं कस्य भवति? नीलो घटः इत्युक्तं तत्र कस्य प्रकारः? नैल्यस्य गुणस्य। घटः इत्यत्र कस्य प्रकारत्वं? घटत्वस्य प्रकारः, घटत्ववान् घटः। तदानीं जातिः एव तत्र प्रकारः। नीलो घटः इत्यत्र नैल्यरूपस्य प्रकारत्वं, घटः इत्यत्र घटत्वजातेः प्रकारत्वं, जातिः अथवा गुणो वा प्रकाररूपेण भवति लोके। अत्र तु भवान् चेतनाचेतनं रूपेण विद्यमानः निखिलप्रपञ्चः ईश्वरस्य प्रकारः इत्येवं रूपेण उपपादयति। तत् कथं सम्भवति भोः? तन्न सम्भवेत् खलु इत्यभिप्रायः। एकं क्षणम्। जातिगुणयोः एव प्रकारत्वं लोके दृष्टं। भवान् तु द्रव्यस्य प्रकाररूपेण वदति। चेतनः द्रव्यम् आत्मा, अचेतनः एते प्रपञ्च घटपटादयः, एते सर्वेपि प्रकाररूपेण परमपुरुषस्य भवति इति वदति। तत्तु कुत्रापि नास्ति खलु इति कदाचित् संशयः स्यात्। यद् प्रकारत्वम् अयुक्तं पदार्थस्य चेतनाचेतनात्मकप्रपञ्चस्य इति चेत् न। यतोहि द्रव्यस्यापि प्रकारत्वं लोकेऽपि वर्तते। कुण्डली देवदत्तः इत्युच्यते। कुण्डली इति चेत् कोऽर्थः? कुण्डलवान् इत्यर्थः। कुण्डलवान् पुरुषः, तस्य विशेषणं किं? कुण्डलः। कुण्डलं तु द्रव्यं खलु। दण्डी पुरुषः इत्यस्ति। दण्डः तत्र विशेषणं, विशेषणं तस्य प्रकारः एव खलु सः दण्डः। नाम दण्डरहितेभ्यः पुरुषेभ्यः दण्डवत्पुरुषं व्यावर्त्य दर्शयति। व्यावृत्तिर्व्यवहारो वा प्रकारस्य प्रयोजनं, विशेषणस्य प्रयोजनं। व्यावर्तकत्वं भवेत्, तद्द्रव्यं वा भवेत्, जातिर्वा भवेत्, गुणो वा भवेत्। कुत्रचित् गुणेन व्यावृत्तिः क्रियते, कुत्रचित् जात्या व्यावृत्तिः क्रियते, कुत्रचित् द्रव्येणापि व्यावृत्तिः शक्या। अतः तत्र जातिरेव भवेत्, गुण एव भवेत् इति तु न नियमः। अतः वदन्ति इति चेत् उच्यते द्रव्यस्यापि दण्डकुण्डलादेः द्रव्यान्तरप्रकारत्वं दृष्टम्। द्रव्यान्तरस्य कृते प्रकाररूपेण दण्डकुण्डलादिकमपि भवति भोः। नाना तत्तु समीचीनं। दण्डकुण्डलादिकं कदाचित् विशेषणरूपेण भवति, परन्तु तदानीं दण्डी इति प्रयोगः अस्ति, कुण्डली इति प्रयोगः अस्ति, दण्डवान् इति प्रयोगः भवति, कुण्डलवान् इत्यर्थो भवति।
नाम मत्वर्थीय प्रत्ययः तत्र भवेत् द्रव्यस्य विशेषणत्वं भवेत् चेत् अत्र तु तत् त्वमिसि इत्यस्ति तत् त्वद्वान् इति नास्ति अतः यत्र द्रव्यस्य विशेषणत्वं तत्र मत्वर्थीयप्रत्ययः लोके भवति अतः अत्र तु मत्वर्थीयप्रत्ययो नास्ति अतः विशेषणरूपेण ग्रहणं कर्तुं न शक्यते इत्यपि कदाचित् आक्षेपः स्यात् अतः तमपि आक्षेपं तेषामेव अनूद्य परिहारं करोति अग्रे ननु च दण्डादेः स्वतन्त्रस्य द्रव्यान्तरप्रकारत्वे मत्वर्थीयप्रत्ययो दृष्टः यथा दण्डी कुण्डली पश्यतु दण्डी दण्डः अस्मिन् अस्ति इति दण्डी अस्मिन् अस्ति इत्येवं रूपेण मत्वर्थीयः अर्थः मत्वर्थीयः अर्थः चेत् सप्तम्यर्थः तद्वान् इत्यर्थे भवति वतुप्रत्ययः मतुप्रत्ययः मतुप्रत्ययः दण्डवान् कुण्डलवान् इत्येवं रूपेण यथा दण्डी कुण्डली इति अतः गोत्वादि तुल्यतया चेतनाचेतनस्य द्रव्यभूतस्य वस्तुनः ईश्वरप्रकारतया सामानाधिकरण्येन प्रतिपादनं न युज्यते यथा गोत्वं विशेषणं भवति तदानीं गौः इति प्रयोगः घटत्वं यदा विशेषणं भवति तदानीं घटः इति प्रयोगः एवं नैल्यं यदा विशेषणं भवति तदानीं नीलः इति प्रयोगः गुणः खलु विशेषणं तत्तु सामानाधिकरण्येन प्रयोगो भवति तादृशसामानाधिकरण्यप्रयोगः द्रव्येषु नास्ति इति पुनरपि भवत्सु आक्षेपः भवेत् अतः वदन्ति अत्रोच्यते गौरश्वः पुरुषो मनुष्यो देवः इति भूतसङ्घातरूपाणां द्रव्याणामेव देवदत्तो मनुष्यो जातः पुण्यविशेषेण यज्ञदत्तो गौर्जातः पापेन कर्मणा अन्यश्चेतनः पुण्यातिरेकेण देवो जातः इत्यादि देवादिशरीराणां चेतनप्रकारतया लोकवेदयोः सामानाधिकरण्येन प्रतिपादनं दृष्टं गौः अश्वः मनुष्यः देवः इत्यादीनामपि एते सर्वेपि के भूतसङ्घातेन उत्पन्नाः पांचभौतिकाः मनुष्याः पांचभौतिकः गौः पंचभूतात्मकः अश्वः एतेषामपि द्रव्याणां प्रयोगः अस्ति सामानाधिकरण्येन विशेषणरूपेण उपपादनार्थं कुत्र देवदत्तो मनुष्यो जातः कथं पुण्यविशेषेण मनुष्यः कः भवति यः अत्यन्तं श्रेष्ठः स एव खलु मनुष्यरूपेण जनिं प्राप्नोति सर्वे तु तादृशं जनिम् उत्पत्तिं न प्राप्तुं शक्नुवन्ति सर्वेषां कृते तत् शक्यं नास्ति पुण्यातिशयेन भूतानां प्राणिनः श्रेष्ठाः प्राणिनां बुद्धिजीविनः बुद्धिमत्सु नराः श्रेष्ठाः अत्र तु लोकभाषायाम् उच्यते भागवतादिषु अपि अस्ति चतुरशीति सहस्रजन्म अनन्तरं कदाचित् पुण्यविशेषेण मनुष्यजन्म प्राप्तिः भवति यदि एतस्मिन्नपि जन्मनि सार्थक्यं न प्राप्तम् उत्तरोत्तर अभिवृद्ध्यर्थं चेतनस्य आत्मनः कल्याणार्थं प्रयत्नः न कृतः तर्हि पुनरपि अधोधः पतति पुनः कियतां जन्मनाम् अनन्तरं पुनः तत्तादृशभाग्योदयः भवति इति वक्तुमेव न शक्यते
नास्मत्कृते कीटरूपेण बैक्टीरियादिरूपेण जन्म, पिपीलिकादिरूपेण न जन्म, तिर्यक् जन्तुरूपेण श्वा शुनक अश्वादिरूपेण गर्दभादिरूपेण न जन्म, गवादिरूपेणापि न जन्म, क्रूरप्राणिरूपेणापि न जन्म, तथापि मनुष्यरूपेण द्विजातौ जन्म, ब्राह्मणरूपेण शास्त्राधिकारिरूपेण विवेकिरूपेण वेद वेदांत अध्ययन योग्यता परिपूर्तिरूपेण जन्म चेत् कियद् महत् पुण्यस्य फलरूपेण प्राप्तं स्यादिदम्। अतः पुण्यविशेषो अस्ति चेदेव मनुष्यो भवति। पुण्यविशेष अतिशयविशेषः वर्तते चेदेव एषः शास्त्राधिकारिरूपेण विवेकिरूपेण ज्ञानिरूपेण जन्म प्राप्नोति। अतः मनुष्यो जातः, देवदत्तः मनुष्यः जातः। सामानाधिकरण्यमस्ति पश्यन्तु। देवदत्तः मनुष्यः जातः। देवदत्ते मनुष्यत्व प्रकाररूपेण उक्तम्। यज्ञदत्तो गौर्जातः, कुतः? पापविशेषेण। यज्ञदत्तः पिपीलिका जातः, तदपि वदन्तु। यज्ञदत्तः गर्दभो जातः पापविशेषेण। कदाचित् शुनको जातः पापविशेषेण। मंदिरस्य कस्यापि पार्पत्यकाररूपेण भूत्वा अधिकारिरूपेण भूत्वा तत्रत्य दोषाणां कृते कारणीभूतः सन् धिक्कृतः सः शुनकादिरूपेण जन्म प्राप्नोति। अतः यावत् परमं दायित्वं तावत् परमं कर्तव्यपरायणतादिकं तु अत्यन्तमपेक्षितम्। अतः दायित्वं तिरस्करणीयमिति नार्थः। तद्दायित्वं जाग्रतरूपेण भूत्वा, जाग्रतो भूत्वा निर्वहणं कुर्यादित्यभिप्रायेण उच्यते, तावदेव। अतः पुण्यविशेषेण पापविशेषेण च तत्सर्वं भवति इति उक्त्वा गौः जातः, अश्वः जातः। जाओ जाओ। तत्र सामानाधिकरण्यप्रयोगः अस्ति। अन्यश्चेतः पुण्यातिरेकेण देवो जातः इति देवादिशरीराणां चेतनप्रकारतया लोकभेदयोः सामानाधिकरण्येन प्रतिपादनं दृष्टम्। अतः सामानाधिकरण्येन प्रतिपादनं द्रव्याणामपि भवति, मत्वर्थीयरूपेणैव भवेदिति नार्थः अस्ति। पश्यन्तु। अतः द्रव्यस्य विशेषणरूपेण अवस्थानं सर्वथा अविरुद्धं। तेषां सामानाधिकरण्यप्रयोगः अपि विना मत्वर्थीयप्रत्ययादिकमपि वर्तते लोकेपि। श्रुतीतिहासपुराणादिष्वपि वर्तते। अतः विरुद्धो नास्ति। अतः परमपुरुषं एतत् चेतनाचेतनशरीरकं परं ब्रह्म इत्येवं रूपेण कथ्यमान वैभवविशेषः यो वर्तते, सः वैभवविशेषः एव तं परमपुरुषम् अन्येभ्यः सर्वेभ्यः चक्रवर्तिसम्राट्रूपेण विद्यमानेभ्यः इंद्रादि लोकपालाः ये वर्तन्ते तेभ्यः चतुर्मुख ब्रह्मा एवञ्च कैलासाधिपतिः शिवः तेभ्यः अपि सर्वेभ्यः व्यावर्त
व्यावृत्य एनं प्रतिपादयति उपपादयति प्रदर्शयति तत्तादृश प्रकारता चेतनाचेतनात्मक प्रपंच प्रकारता परमपुरुषस्य अत्र अभिधीयते इत्यभिप्रायेणैव अर्थः निर्वाह्यः इत्यभिप्रायः। अयमर्थः यदि पुनः निरूपयति तत्कथमिति अग्रिमे वर्गे आलोकयामः। श्रीमते रामानुजाय नमः। कृते किञ्चित् दायित्वमस्ति तत्र गन्तव्यम्, अनन्तरं पश्यामः। पारायणं यथा सौकर्यं भवन्तः कुर्वन्तु।